हरिः ॐ आनो भद्राः क्रतवो यन्तो विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृदे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्राशु मतिर्जो यतां देवानागुंरतिरविनो निवर्तताम् देवानागुं सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहो महे वयं भगं मित्रमदितिं दक्षमश्रीधम्म अर्यमणं वरुणगुं सोममस्विना सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुवतु वेखयं तन्माता पृथिवी तत्पिता द्योः तद्ग्रावाणः सोमसुतो मयो भुवस्तदस्विना शृणुतं धृष्ण्यां युवं तमीशानं जगतस्य सुखस्पतिं धियञ्जिन्वमवशे भूमहे भयं पूषानो यथा वेदसामशद्वृदे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु पृषदश्वा मरुतः पृश्निमातरः शुभं यावानो विदतेषु जगमयः अग्निजिह्वा मनवः सूरचक्षुषो विश्वे नो देवा अवशागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोर्विवसेमहि देवहितं यदायुः शतमिन्नो शरदो अन्ति देवा यत्रा न शक्राजरसन्तनो नाम पुत्राशो यत्र पितरो भवन्ति नो मद्यारीरिषत युगन्तः आदितिर्द्योरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिः यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यः भयं पशुभ्यः गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहमजानि गर्वध्वम त्वमजासि गर्वधम्म अम्बे अम्बिके मालिके नमानयति कशन स्वशस्त स्वसद्रिका स्वद्रिका काम्पिल्लवासिनी सुशान्तिर्भवतु।